कठिनायते, किंतु पद्यस्मरणं सहजं सुलभं सामान्यमस्ति। अतः पद्यमुखेन व्याकरणस्य स्मरणं श्लोक सिद्धांत कौमुद्या उद्देश्यमस्ति। इदानीम् अस्माकं मंगलाचरण श्लोके एव चमत्कारं पश्यामः। व्याकरण बलेन कीदृशः चमत्कारः समुत्पाद्यते इति भवन्तः अत्र अवलोकयितुं शक्नुवन्ति। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अत्र अस्माभिः व्याकरण बलेनैव पार्वतीं पात् इति पार्वतीपः, रमायः ईश्वरः इति रमेश्वरः, शिवः हरिः अथवा हरिहरौ इति रूपेण अस्माभिः चमत्कारः अवलोकयितुं शक्यते। साम्प्रतं विष्णुसहस्रनाम्नः एकं पद्यमत्र उपस्थापयामि। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमोदराधर्षः कृतज्ञः कृतिरात्मवान्। भगवतः कतिचन अभिधानानि भवन्ति। ईश्वरः विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमः। न उत्तमः इति अनुत्तमः अयमेव सामान्यः विचारः स्यात्, किन्तु प्रहेलिका अस्ति विष्णु सहस्रनाम स्तोत्रम्। तत् किमुक्तं? विष्णोर्नाम सहस्रस्य वेदोक्तास्ति प्रहेलिका यस्या जिज्ञासया सम्यक् प्रायतन्त महर्षिः। अत्र प्रहेलिकाः सन्ति, भगवन्नाम्न्यपि प्रहेलिकाः। एतदेव नाम किमर्थं? परेशानं नमाम्यहम्। परेशान होते हैं ना आप लोग, परेशानं नमाम्यहम्, परेशान को नमस्कार। जो जो परेशान है सबको कह विच्छेदः परधन ईशान। ईशान नाम परात्पर शिवः। तर्हि परात्पर शिवं नमामि परेशानम्। अतः कथं चमत्कारः उत्पद्यते? शारदा शारदा। अत्र वाक्दोषः नास्ति, उच्चारण दोषः नास्ति। सारं ददाति इति शारदा, सा का शारदा। अतः कथं चमत्कारः उत्पन्नः भवति? अत्र न उत्तमः इति अनुत्तमः भावः नास्ति, अपि तु किमस्ति? अविद्यमानार्थको बहुव्रीहिः। अविद्यमानः उत्तमः अस्मात् इति अनुत्तमः। अन्यत्रापि उक्तं सर्वद्रव्येषु विद्यैव द्रव्यमाहुरनुत्तमम्। अतः अनुत्तमं द्रव्यं किं? विद्या। किमर्थम्? अविद्यमानः उत्तमः अस्मात्, इससे अच्छा कुछ नहीं है। अतः अविद्यमानः उत्तमः अस्मात् इति अनुत्तमः। अनुत्तमः कः? विष्णुः। कथम् अनुत्तमः इति ज्ञातः खलु? साम्प्रतं संस्कृते पदशुद्धतायै व्याकरणं शरणीक्रियते। अत्र कश्चन अतीव विख्यातः विद्वान् भवति, पंडितः अंबिकादत्तव्यासः। नाम स्मर्यते कदाचित्। कः ग्रन्थः तस्य उपन्यासः प्रसिद्धः? शिवराजलीला। तेन कश्चन ग्रन्थः लिखितः। कः? गुप्ताशुद्धि प्रदर्शनम्। तस्य सामान्य लोकभाषायां नाम किम्? पंडित पछाड़। पंडित को भी पछाड़ दे, पंडित को भी हरा दे। अतः तत्र कीदृशाः श्लोकाः सन्ति जानन्ति वा? यत्र गुप्ताशुद्धि प्रदर्शनमस्ति। कर्तृपदं किं, कर्मपदं किं, क्रियापदं किं, यः जानाति स पंडितः इति ललकारपूर्वकं ते श्लोकाः वर्तन्ते। अतीव लघु ग्रन्थः, लघुकायः ग्रन्थः, किन्तु पंडितमपि तत्र विचारयितुं स ग्रन्थः क्षमः अस्ति। अग्रे व्याकरणे प्रहेलिकाः अस्माभिः बहुधा श्रूयते एव। काचं मणिं काञ्चनमेकसूत्रे रत्नासि बाले किमिदं विचित्रम् पाणिरे एकसूत्रं श्वानं युवानं मघवानमाह। अतः श्रव युव मघवनाम तद्धिते इति सूत्रस्य विषये ईदृशः रचना श्लोकः प्रसिद्धः। एवमेव पाणिनीय सूत्रस्य उदाहरणेन मालाकारिका वदति यत् शुनकस्य युवकस्य मघोनः एकस्मिन्नेव सूत्रे यदि उपस्थापनं शक्यं तर्हि मम मालिकायां काचः मणिः काञ्चनम् इत्येतेषां संयोगः कथं न स्यात्। बालं भट्टः कश्चित् विद्वान् अस्ति। तेन सूत्राणां
तथा गुम्फनं कृतं तथा प्रयोगः कृतः येन श्लोक रचना संजाता। पुत्रः पुंजोदिकं शीलं धर्मं चरति रक्षति वशंगतः पितुर्यच्च पश्चात् कृत्यः तदर्हति। तर्हि एते सर्वेपि एतानि सर्वाण्यपि पदानि सूत्राणि कस्मिन् कस्मिन् अध्याये पादे किं सूत्रमिति भवन्तः अत्र द्रष्टुं शक्नुवन्ति। अत्र दशपाणिनीय सूत्राणि छन्दोरूपेण उपस्थापितानि। तच्च विदुषा बालं भट्टेन उक्तं मम पुत्रः मनुष्येभ्यो अप्यधिकं शीलं धर्मं चरति रक्षति च स पितुः वशंगतः कर्तव्यानि च कर्तुम् अर्हति इति पुत्रस्य परिचयं ददाति। एवमेव ईदृशः प्रश्नः का काली का मधुरा का शीतलवाहिनी गंगा कम संजघान कृष्ण कम बलवंतम न बाधते। पश्यतु अनुवादेन संस्कृतस्य रसास्वादः न शक्यते। अस्य पद्यस्य अनुवादः एव नास्ति कस्यामपि भाषायां। किमर्थं? चमत्कारः नष्टः भवति। अतः अनुवादेन वस्तुतः केवलम् अर्थग्रहणं कर्तुं शक्यते, रसास्वादनं तु मूले। का काली काक आली पंक्तिः इत्युक्ते काकानां पंक्तिः सा काली भवति। का मधुरा काम धुरा कामदेवस्य धुरा अर्थात भारः सा मधुरा भवति। का शीतलवाहिनी गंगा काशी तलवाहिनी गंगा कम संजघान कृष्णः तदेव उत्तरमस्ति कंसं जघान कृष्णः। पुनश्च कम बलवंतं न बाधते घर्मः घर्मः शीतलम् कम बलवंतं न बाधते शीतं कम बलवंतं। इदानीं चतस्रः प्रहेलिकाः उपस्थापिताः एवं शतं प्रहेलिकाः द्रक्ष्यामः। तर्हि कथं तत्र व्याकरणम् अन्वेति कथं च तेषाम् उत्तराणि व्याकरणज्ञानं वर्धयन्ति एतस्मिन् विषये वयम् आयासं कुर्मः। प्रथमः श्लोकः कः? एते श्लोकाः सरलात् कठिनं प्रति गच्छन्ति। किमर्थं? व्याकरणस्य कुत्रचित् लोपः अस्ति चेत् कः लोपः? व्याकरणमुखम्। अतः आदौ अस्माभिः सरलतया सन्धिनियमानां क्वचित् अवहेलना अपि कृता अस्ति। तथापि किञ्चिदिव बालानां सुप्रवेशम् आलक्ष्य यतश्च सामान्यबालकानां कृते इमे श्लोकाः रचिताः तदालक्ष्य श्लोकाः रचिताः। तर्हि मङ्गलशब्दरूपेण प्रोच्यते एकम् अक्षरम् अक्षरं रक्षर ब्रह्म किं तत् स्यात् जापेन पुण्यदायकम्। अत्र कदाचित् एते एतस्यामेव वर्गप्रहेलिकायां तत् अक्षरं ब्रह्मरूपं निगूहितमस्ति। अन्वेषयन्तु। ओम नैव श्री श्री अस्ति न वा? नास्ति। ओंकार एव शुद्धम् उत्तरम्। किमर्थं? श्री विसर्गरहितमस्ति। श्री शब्दस्य रूपाणि वदन्ति वा? श्रीः। किमर्थम्? अवितन्त्री तरि लक्ष्मी रीधि श्रीणामुनादिषु सप्तानापि शब्दानां सुलोभो न कदाचन। अतः लक्ष्मीः श्रीः इत्येवं रूपाणि भवन्ति। अतः शुद्धम् उत्तरं किम्? ओम। द्वितीयम् इदानीं सरलात् कठिनं प्रति शनैः शनैः पद्यानि कठिनानि भविष्यन्ति। देवराजेन सम्बद्धं धनुरस्मिनघातकं बहुवर्णसमाविष्टं वर्षाकाले भवाम्यहम्। किमस्ति उत्तरम्? अस्ति वा कुत्रचित् वर्गप्रहेलिकायां? कुत्र? अधः। इन्द्रधनुं पिपासितेन चातुर्यं दर्शितम् एकदा मया कोकिलसदृशं रूपं कर्कशोऽहं कथं पुनः। कः? काकः कुत्र अस्ति? अस्ति वा कुत्रापि? कस्यां पंक्तौ? उपान्तिम पंक्तौ उपान्तिमः अक्षरं पुनः तृतीयायां पंक्तौ अन्तिमम् अक्षरं काकः। पशूनां पक्षिणां चापि
रुचिपूर्ण कथानकैः बालानां नीतिशिक्षायै को ग्रन्थो विष्णुशर्मणः। अस्ति वा उत्तरम्? अस्तु। ओम काकः इंद्रधनुः पंचतंत्रम् उपृष्ठात् अधः। अग्रे भोजन भोजन मद्विना प्राप्तिं भजनं तव दुष्करम् पंडितानां प्रियं श्राद्धे याचकेभ्यश्च दुर्लभम्। किं तत्? अस्ति वा भोजनं? कुत्र? अधस्तादुपरि भोजनं पंडितानां प्रियं श्राद्धे किं भवति? नारदस्य प्रिया सैषा वाणी पाणि सुशोभना रुद्रस्यापि प्रसिद्धा सा तंत्रितान निनादिनी अथवा तंत्रिभिर्मापिता हि सा वीणा। अस्ति वा? पंडितानां प्रयोगाय पंडितैरेव निर्मितं क्षणं दिनं तिथिर्मासः सर्वमेव ममोदरे पंचांगम्। निर्जले निर्जने स्थाने वासो मम न दुष्करः सुदीर्घास्ति मम ग्रीवा नौकाख्यातो मरुस्थले पुष्करः। एतत् सर्वे विद्वांसः सन्ति। चत्वारि मम पादानि नैव धेनुर्न घोटिका कलौ शक्तिस्वरूपाहं नेतारो मम सेवकाः। तत्र पश्यतु प्रहेलिका वर्ग प्रहेलिकायाम् आसन्धि कुत्र अस्ति? प्रथमं द्वितीय पंक्तौ द्वितीयं तृतीय पंक्तौ तृतीयम् आसन्धि। पद्भ्यां विनैव गच्छामि यजानदपि साक्षरं मुखं विनैव भाषेऽहं सुखं दुःखं च सर्वतः। पत्रं कुत्र अस्ति शब्दः? प्रथम पंक्तौ पत्रं सरलं रेखा रूपेण। जटा वस्त्रस्य धर्ताहं जलगर्भो न वारिदः त्रीणि नेत्राणि मे सन्ति शिवो नास्मीति बुध्यताम्। नारिकेलः। अस्ति वा? अन्नदाता धरापुत्रः परिश्रमी भवाम्यहं सरलः क्षेत्रजीवोऽहं सर्वसम्मानभाजनम्। कृषकः। अस्ति वा? कुत्र? अधस्तादुपरि अस्ति। अग्रे मध्ये लुप्ते हि मूकोऽहं त्र्यक्षरमेकपुच्छकं गणपतेः प्रियो जीवो गणपतिश्च मे प्रियः। कुत्र अस्ति? अधस्तादुपरि। अंत्यवर्णविहीने तु पूर्वरूपो भवाम्यहं दूरतो दर्शने रम्यो निकटतो महाकृतिः। कुत्र अस्ति? पर्वतः। अत्र क्वचित् दीपक महोदय। अग्रे नभसि सागरे चैव भूमौ च कठिनस्थले राष्ट्रसीम्नि प्रतिष्ठेऽहं राष्ट्ररक्षा च मे व्रतम्। सैनिकः। कुत्र? मध्य अक्षरात् पुनः सएवादि सएवान्तु मध्ये मा वर्तते सदा मेलनं चैव शब्दानां विभक्तिलोपपूर्वकम्। समासः। मा इति शब्दस्य कः अर्थः? निषेधार्थकः मा इति शब्दः। मा निषाद प्रतिष्ठान त्वमगमः शाश्वती समा। इतोपि लक्ष्मी। लक्ष्मी इति कथम्? मा इत्युक्ते लक्ष्मी। माधवः। माधवः इत्युक्ते लक्ष्म्याः पतिः कः?
विष्णु माधव इतोपि मृत्योर्मुक्षीय मामृतात् मा इत्युक्ते आमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा आमायन्तु मायान्तु इत्युक्ते किमस्ति उपसर्ग खलु आम् उपसर्गः मायान्तु अर्थात् मां प्रति आयान्तु वेद वाक्येषु उपसर्गः धातुः अपरत्रापि भवितुमर्हति अतः मां प्रति आयान्तु इतोपि विशेषार्थः कः आमायन्तु यन्तु इति कः धातुः यान्तु नास्ति यन्तु अस्ति इणगतौ इति धातोः लोट् लकारे प्रथम पुरुष बहुवचने यन्तु मा गच्छन्तु ये अत्र तिष्ठन्ति ते अत्रैव तिष्ठन्तु वर्गे मध्ये घर्मवशात् मा यन्तु मा आयान्तु मां प्रति आयान्तु मा यन्तु मेरी तरफ आओ यहाँ से मत जाओ अवगतम अतः मा अग्रे पुराणमस्ति तन्नाम्ना लक्ष्मीश्च तत्र तिष्ठति विष्णोर्वै नाभि पुष्पं किं महती गणना हि तत् पद्मः पद्मं पद्मः न भवति वा पश्यतु एकवारं शब्दकोशम् अग्रे भारतस्य प्रतिष्ठाया मन्येऽहं वर्धकः सदा कर्मसु कौशलत्वेन गीतायां कथितोऽस्म्यहम् योगः कथं गीतायाम् उक्तः योगः अर्जुन विषाद योगः प्रत्येकम् अध्यायस्य नाम्नि योगः अस्ति निष्काम कर्म योगः जलम् आगतं पश्यतु जलं पिबति पादेन चलितुं नैव शक्यते तस्य च छत्र रूपस्य तुष्यति शरणागतः दीपकः वृक्षः कथं जलं पिबति पादेन पादपः पश्यतु संस्कृतस्य शब्दः अस्ति तरुः आङ्ग्लभाषायां गत्वा किं जातं तरुः इत्यस्य अपभ्रंशः ट्री किन्तु संस्कृते नैके शब्दाः सन्ति वृक्षस्य कृते एकः अपि शब्दः पर्यायवाची नास्ति एकोऽन्यस्य किमर्थं जलमस्ति भवतां पार्श्वे संस्कृते कति शब्दाः सन्ति जलस्य कृते वदन्तु बहवः सन्ति इति तु सामान्य उत्तरम् 108 वारी वर्गे कति सन्ति अमरकोशे 27 कति सन्ति पुनः निघण्टुकोशे शताधिकं किन्तु एकः अपि शब्दः अन्यस्य शब्दस्य सिनोनिम् नास्ति पर्यायवाची नास्ति सर्वेपि जलार्थक शब्दाः भिन्नं भिन्नं जलं सूचयन्ति आङ्ग्लभाषायां कति शब्दाः वाटर मैक्सिमम इतोपि पुनश्चेत् एक्वा इति अधिकाधिकं द्वितीयः शब्दः किन्तु संस्कृते 27 शब्दाः तु वारिवर्गे उक्ताः जलं के सामान्यं जलं घनरसः अर्थात् बारिश का पानी इत्युक्ते भवतां कूप्यां यदस्ति तद् घनरसः नास्ति तद् जलमस्ति घनरसः नास्ति शम्बरं किं भवति जलं शम्बरं किं भवति कीदृशं जलं शम्बरः अर्थात् पर्वतः तत्रत्यं जलं किं शम्बरं पर्वतीयं जलं किं शम्बरम् एवमेव तवे पूर्त्य यातीति तोयं भिन्नः एवमेव इतोपि शब्दाः भवितुमर्हन्ति उदाहरणार्थं
इतोपि कबन्धः कबन्धः इत्युक्ते क इत्युक्ते जलं केशवं पतितं दृष्ट्वा अग्रे पांडवा हर्षमाप्नुयुः रुदन्ति कौरवाः सर्वे हा हा केशव केशव पांडवाः सन्ति कौरवाः रुदन्ति कथं केशवः हा हा केशव क इत्युक्ते जलम् भवन्तः जानन्ति वा आङ्ग्लभाषायाम् अक्षरद्वयमेव अस्ति यद्धि अक्षरमपि अस्ति शब्दः अपि अस्ति तत् किं किम् किं किम् ए मैंगो ए मैन इत्युक्ते एक मैंगो एक आदमी एक कॉमन पीपल है कॉमन मैन इत्युक्ते आम आदमी एंड आई इत्युक्ते माई सेल्फ अवगतम् किन्तु संस्कृते तु प्रत्येकम् अक्षरं शब्दः अस्ति अ अ अ किमस्ति अन्तिमं सूत्रं तत् किम् अकारः ओंकारश्चात् शब्दश्च द्वावेतौ ब्रह्मणौ पुरा अत कह दीजिए अ कह दीजिए वो क्या है ब्रह्म का वाचक है ओम जो हम बोलते हैं उसमें प्रथमाक्षर क्या है अ अतः मंगलादीनि मंगलवद्यानि मंगलान्तानि च शास्त्राणि विद्यन्ते तर्हि अन्तिमं मंगलं किम् अ तर्हि अ इत्युक्ते ब्रह्म एवमेव प्रत्येकम् अक्षरस्य कश्चन अर्थः भवति एतदर्थं कोशग्रन्थाः सन्ति एकाक्षर शब्दकोशः एकाक्षर शब्दकोशेषु तर्हि क इत्युक्ते जलं क इत्युक्ते बन्ध इत्युक्ते डैम बन्ध इत्युक्ते डैम वाटर बन्धः एवं ख इत्यस्य कः अर्थः आकाश खचरस्य सुतस्य सुतः खचरः खचरी जननी न पिता खचरः खचरस्य सुतेन हतः खचरः खचरी परिरोदिति हा खचरः अवगतम् खचरस्य सुतस्य सुतः खचरः खचरः इत्युक्ते खेचरति इति खचरः इत्युक्ते पवनदेवः खचरस्य सुतः कः भगवान हनुमान तस्य सुतः कः भीमः आसीत् वा न वा खचरस्य सुतस्य सुतः भीमस्य सुतः कः घटोत्कचः स राक्षसः आसीत् खेचरति स्म अतः खचरस्य सुतस्य सुतः खचरी जननी घटोत्कचस्य माता का हिडिम्बा सा खचरी आसीत् न पिता खचरः पिता इत्युक्ते घटोत्कचस्य पिता कः स खचरः आसीत् खचरस्य सुतेन हतः खचरः इत्युक्ते खचरः अत्र सूर्यः सूर्यः अपि खेचरति अतः तस्य सुतः कः वर्णः खचरस्य सुतेन हतः खचरः इत्युक्ते घटोत्कचः खचरी परिरोदिति हा खचरः अवगतम् एवमेव वाणी बाणो बभूव हा इत्युक्ते निश्चयेन तर्हि एकैकः अपि वर्णः आत्मनि वर्णः अपि अस्ति अक्षरमपि अस्ति एकाक्षर शब्दकोशस्य अनुसारेण किन्तु आङ्ग्लभाषायां तथा सामर्थ्यं नास्ति कुत्र स्मः पश्यतु पादपः पादेन पिबति इति पादपः शब्दः अस्ति किन्तु वृक्ष इति शब्दस्य अर्थः भिन्नः तरु इति शब्दस्य अर्थः भिन्नः पुनः पादप इति शब्दस्य सर्वेपि वृक्षवाचकाः एव शब्दाः किन्तु कांटेक्स्ट ओरिएंटेड लैंग्वेज भवति संस्कृतम् शब्द प्रयोग मात्रेण ज्ञास्यते अत्र संदर्भः कः अवगतम्
यथा दारा इति शब्दः कस्मिन् लिङ्गे अस्ति? दारा आकारान्त स्त्रीलिङ्गे नास्ति, पुल्लिङ्गे अस्ति। अर्थः कः? पत्नी, दारा महिला। किन्तु पुंसि भवतु नाम सदापि या कापि महिला दारा इति शब्देन वक्तुं न शक्यते। या गर्भवती भवति सा एव दारा इति शब्देन पुंवत् चलति इति भावनया दारा इति शब्देन सा व्यवहर्तव्या। अतः दारा शब्दः प्रयुक्तश्चेत् तस्य अर्थः स्पष्टः भवति। अतः कांटेक्स्ट ओरिएंटेड लैंग्वेज भवति संस्कृतम्। शिरसा काशते ज्योतिस्तैलं पुच्छेन क्रियते कुंभकारकुले जातः समारंभे च। दीप प्रज्वलनं जातं वा न? प्रज्वलनं कथं भवति? शब्दः कथं लिख्यते? कः उपसर्गः? पुनः जकारद्वयं। जकारद्वयं भवेत् वा न वा? नैव। किमर्थम्? उज्ज्वलम् इत्यत्र भवति, प्रज्वलम् इत्यत्र न भवति। उत् उपसर्गः अस्ति, अतः जष्ट्वं भवति। प्र इति उपसर्गे तु सकारस्य अभावः अस्ति, अतः प्रज्वलनम्। राष्ट्रध्वजस्य मध्ये अस्ति नारायणाङ्गुलीयकम्। राजते च रथस्यादस् प्रयाणामेकमुत्तरम्। किमस्ति? चक्रम्। चक्रार्पङ्क्तिरिव वाक्यपङ्क्ति। कर्णपरिक्रमां कृत्वा नासिकायां च तिष्ठति। नेत्रम्। पत्रं मार्गस्तथा ग्रन्थः सर्वं तेन प्रदर्श्यते। उपनेत्रम्। कुत्र अस्ति उपनेत्रम्? द्वितीय पंक्तौ वामतः दक्षिणं प्रति। यात्रायां युद्धकाले वा नयति सर्वदा जनान् व्योम विहरणं शीलं नैव पक्षी न वारिदम्। कथं? यात्रायामपि गच्छति, डोमेस्टिक एयरलाइन्स, युद्धकाले फाइटर जेट्स, अतः नयति सर्वदा जनान्। अग्रे क्षणे जले क्षणे भूमौ क्षणे कीटं च खादति उत्पत्ति गतिशीलस्य केशलेशो न विद्यते। मण्डूकः। अनुवृत्तिर्भवति। कीदृशी अनुवृत्तिः? अनुवृत्तिः मण्डूकप्रति अनुवृत्तिः। कथं भवति? एकस्य पूर्वतनीयस्य सूत्रस्य अर्थः अपरत्र अग्रिमे सूत्रे अन्वेति, किन्तु यदा अनुवृत्ति अस्माभिः अन्यस्मात् सूत्रात् आद्रियते तर्हि सा अनुवृत्तिः मण्डूकप्रतिन्यायेन क्रियते। कुत्र अस्ति मण्डूकः? अधः। भवन्तः विद्वांसः सन्ति एतावत्। अग्रे किरीटी नैव राजास्ति नीलकण्ठो न शङ्करः नृत्यन् मेघगणं दृष्ट्वा प्लुतं स्वरं करोति सः। मयूरः। ऊकालो ह्रस्व दीर्घकृतः। कथं? ऊकालः किं भवति? वाम काल एव ऊकालः किम्? उश्च उश्च ऊश्च तत् किमस्ति? कुकुडूकु। कुकुडूकु किमस्ति? किमस्ति? एकमात्रो भवेत् ह्रस्वः द्विमार्गो दीर्घ उच्यते। त्रिमार्गो कृतो ज्ञेयो व्यञ्जनश्चार्धमात्मकम्। तत् अस्माकं पाणिनीय शिक्षायां पक्षीणां ध्वनिम् आसाद्य आचार्यैः कालस्य गणना कृता। कालस्य गणना कथम्? एकमात्रा कालं कः वदति? चाशस्तु वदते मात्राम् द्विमात्रो वायसो ब्रवीत्। शिखी वदति त्रिमात्रं नकुलस्वर्धमात्रिकम्। अवगतम्? अतः मयूरः कथं वदति?
तत्र दूरे वदति किलोमीटर पर्यन्तं दूरे वदति चेदपि अत्र ध्वनिः श्रूयते। अतः तादृशः ध्वनिः अस्ति। किरीटी अस्ति वा? यथा शिखा मयूराणां नैव राजा अस्ति। नीलकण्ठो न शङ्करः, नीलग्रीवः कः? मयूरः। नृत्यं मेघगणं दृष्ट्वा प्लुतं स्वरं करोति। तर्हि प्लुतस्वरं कः करोति? मयूरः। कुत्र अस्ति? कस्मिन् कस्यां पङ्क्तौ? अधस्तादुपरि मयूरः। कापि नारी विचित्रा सा। आगे आगे मत चलो। दिने पुरुष संगिनी निशाया अंधकारे तु त्यजते स्वामिनं सदा। छाया। स्वामी स्वामी विवेकानंदः। स्वामी कथं लिख्यते? समासः क्रियते चेत् कथं लिख्यते? समासाभावे कथं लिख्यते? किमर्थं? स्वामी इति शब्दः। अतः स्वामी विवेकानंदः इति समस्तं पदं, किन्तु स्वामिना विवेकानंदेन इति करणीयम्। स्वामी इति दीर्घं ईकारं विलिख्य विवेकानंदेन क्रियते चेत् तत् असाधु। यथा श्वेतं तथा कृष्णं किमपि समराङ्गणम् अश्वाः सन्ति गजाः सन्ति रक्तपातो न विद्यते। चतुरंगम। चतुरंगम किम? चेस। वस्तुतः चेस मध्ये किं भवति? अद्यत्वे तु यत् मानकं रूपम् अस्ति तत्र ब्लैक एंड व्हाइट, तत्र द्वौ एव जनौ भवतः। प्रज्ञानानंद विशेषं कृतवन्तः। किं कृतवान् सः? चेस मध्ये इदानीं नंबर 1 यः आसीत् तमपि सः पराजितवान्। अहं पराजितः, तेन पराजितः। किं? सः पराजितः। पराजित शब्दस्य विचारः स्यात्। सः जितः। सः जितः इत्युक्ते प्रज्ञानानन्दः जितः। कः अर्थः? नैव, पराजयं प्राप्तवान्। सः जितः केन? शत्रुणा। तर्हि सः जितः इत्युक्ते सः पराजितः इति अर्थः। ठीक है ना गुरुजी? कहीं गलती हो तो बता दीजिए। आचार्याणां पुरतः भाषणे संकोचः अपि भवति, लज्जा अपि भवति। अस्तु, तर्हि चतुरंगम चत्वारि अंगानि आसन्। अंगम इत्यस्य कः अर्थः? अग्नि। अग्नि इत्युक्ते निरुक्ते किम् उक्तम्? अग्नि इत्युक्ते ऊर्ध्वम अंगम गच्छति इति अग्निः। आग जल रही है। ठीक है। कौन सा लिंग में है आग शब्द? यहाँ हिंदी में स्त्रीलिंगे, किंतु संस्कृते पुल्लिंगे। बहुधा किं कुर्वन्ति छात्राः? हिंदी भावनया आग इति अग्नि इति पदं स्त्रीलिंगे व्यवहारं कुर्वन्ति, किन्तु संस्कृतेन किमस्ति? पुल्लिंग शब्दः अस्ति अग्निः। तर्हि तत्र किं भवति? चत्वारि अंगानि भवन्ति, चतुरंगम। तत्र चत्वारः जनाः क्रीडन्ति स्म। इदानीं यथा गजद्वयम्, अश्वद्वयम्, उष्ट्रद्वयं यथा भवति न चतुरंगे, पुरा तथा नासीत्। पुनः एकः एव गजः, एकः एव अश्वः, एकः एव उष्ट्रः, एवं एकः एव आसीत्। तर्हि चत्वारः जनाः मिलित्वा तत् क्रीडन्ति स्म इति कारणतः तस्य नाम किं? चतुरंगम। अद्यत्वे तत् मॉडिफाई अभवत्, विकसितम् अभवत्, अतः जनद्वयं भवति। पुनः
तस्य सरल जीवस्य घोटक सदृशं मुखं कुलाल रजिकौ मित्रे शीतलायाश्च वाहनम्। कुलाल इत्युक्ते कुंभकारः, रजकः इत्युक्ते किमुक्तम्? नग्नक्षपणके देशे रजकः किं करिष्यति? किं करिष्यन्ति वक्तारः श्रोता यत्र न विद्यते नग्नक्षपणके देशे रजकः किं करिष्यन्ति? यदि एकः अपि श्रोता नास्ति तर्हि वक्तारः किं करिष्यन्ति? कं वदिष्यन्ति? कं ज्ञापयिष्यन्ति? कं प्रति किञ्चित् बोधयिष्यन्ति? यदि एकः अपि श्रोता नास्ति। पुनः नग्नक्षपणके देशे दिगंबर साधूनां प्रदेशे रजकस्य किं कार्यम्? अतः कुलालः रजकः इत्येतौ मित्रे, मित्रे अथवा मित्रौ। मित्रः शब्दः न भवति वा? भवति। सूर्यवाचकः मित्रः इति सूर्यवाचकः। अन्यथा मित्रं मित्रे मित्राणि। अवगतम्? शीतला का शीतला माता। अग्रे जीवनं जलमेवेति सुनेत्रा सुच्यते मया सागरतनयः कोऽहं राशिचक्रे भवाम्यहम्। मीनः कथं? मीनाक्षी इति शब्दः। विग्रहं करोतु मीनाक्षी। समासं वदतु। मीन इव यस्याः। अवगतम्? सागरतनयः कोऽहं? सागरसुतः मीनः। राशिचक्रे अंतिमा राशि 12तमी राशि, 12तमी राशि। सम्यक् वा? अथवा 12तमः राशि, 12तमः राशि। किमर्थं? राशि शब्दः पुंसि अस्ति। अस्तु अग्रे वस्तु शाकं फलं ग्रन्थो यत् किमपि भवेन्महत् कुतोपि मां तिरस्कृत्य न भवान् नेतुम् अर्हति। स्यूतः। अवगतम्? यदि प्रभूत संख्यायाम् अस्ति किमपि वस्तु तदानीं वस्तु शब्दस्य रूपाणि वदन्तु। वस्तुं पुनः द्वितीयायां हस्ते भवानि वा भित्तौ सूचिके द्वे समाहिते केन्द्रे ममैव वर्तेते धावितेऽपि न गच्छतः। सरलात् कठिनं च। घटी। कथं? हस्ते भवानि वा भित्तौ सूचिके द्वे समाहिते। वही तो कहेंगे सर तीसरी भी है सेकंड वाली, किंतु तत् समय दर्शनाय तु नोच्यते बहुधा। केन्द्रे ममैव वर्तेते धावितेऽपि न गच्छतः। अस्तु नास्ति ग्रहण कालोऽयं रात्रिस्तु पुनः पूर्ण यौवने चंद्रोदय कथं नास्ति पंचांगं पश्य कातिथि। पीतेन सह नीलस्य संगे वर्णः प्रजायते वृद्धिर्भवतु वर्णस्य धारायां तस्य नाम किम्? कलर कॉम्बिनेशन बहुत ही मानो। पीला और लाल मिलाते तो क्या होता है? पीला और लाल, ऑरेंज। नीले और हरे को मिलाना है, सॉरी पीले और नीले को मिलाना है। हरित वर्ण, हरित वर्ण। वृद्धिर्भवतु वर्णस्य धरायां तस्य नाम किं? स वर्णः कः? गो ग्रीन सेज द ट्री। इत्युक्ते सर्वत्र ग्रीनरी स्यात्, अन्यथा यथा इदानीं दुर्दशा अस्ति तथैव दुर्दशा गर्भवशात् भविष्यति। अस्तु न एवादि न एवान्तो मध्ये म तस्य तिष्ठति सानिध्ये गुरुदेवानां वर्ण्यमन्त्रं विना वद।
नमः। वायुगर्भोऽस्मि देवो न गोलोऽहं न वसुन्धरा अधो निक्षेपणेनापि प्रत्यागमनशीलता। कंदुकः अथवा कंदुकम, कंदुकः कंदुकम एकं वदतु। कंदुकम नास्ति, शुद्धमस्ति। कंदुकमपि भवति, कन्दुकः अपि भवति। मद्विना रामतातस्य नामोल्लेखः कथं भवेत्? गीतायाः साक्षीभूतोऽहम् कोऽहमिति विचार्यताम्। सरलात् कठिनं प्रति। रथः, रथ शब्देन विना रामतातस्य नाम कथं स्यात्? दशरथः, दश इत्येव वदिष्यति रथ शब्दमनुक्त्वा न वा? तात, तात शब्दस्य का अर्थः? नैव। तात चन्द्रापीड विदित वेदितव्यस्य ते नाल्पमप्युपदेष्टव्यमस्ति। स्मर्यते शुकनासोपदेशे। तात शब्दः प्रयुज्यते पूज्ये पितरि चात्मजे। पिता को भी तात कहते हैं, बेटे को भी तात कहते हैं। ठीक है, तो तात एक ऐसा संबोधन है जो कॉमन है किसी के लिए। यहाँ भरतपुर में स को तय बोलते हैं। ठीक है, बहुत सी जगह स को है बोलना या स को तय बोलना, ऐसा लोग जो है अपभ्रंश भाषा में रहता है। तो तू तो मतलब तुम तो, तू तो तातो तात ते तात तातो तू ते। तुम तो ताते, ताता मतलब गरम, ताता हो जाता, बच्चे में ताता हो जाता है गरम गरम। तू तो तातो तात ते, तेरे पिताजी से भी ज्यादा गरम स्वभाव का है। और तात तातो तू ते, और पिताजी तेरे से ज्यादा गरम स्वभाव है। अतः तात इति पूज्यस्य कृते पितुः कृते आत्मजस्य कृते। तर्हि अत्र पितुः कृते तात शब्दस्य प्रयोगः अस्ति। नाम तातस्य नामोल्लेखः कथं भवेत्? गीतायाः साक्षीभूतः कः? रथः। रथे विषये गीता ज्ञानं दत्तं, कोऽहमिति विचार्यताम्। अवगतं? तर्हि पीतं पुनः नीलं समाकलय्य हरितवर्णं वयं निर्मातुं शक्नुमः। दूरे गतोऽपि मे स्वामी निश्चिन्तो नैव तिष्ठति ज्ञात्वापि मम सुस्थैर्यं शौर्यं मे शङ्कते सदा। दूरे गतोऽपि मे स्वामी निश्चिन्तो नैव तिष्ठति। गृहं, गृहं कथं? दूरे गतोऽपि मे, गृह स्वामी दूरं गत्वापि गृह भवति, गृह भवति। केचन जनाः गृहः इति वदन्ति, गृहा राज्यं प्रयच्छन्ति, गृहा राज्यं हरन्ति च, तद् भिन्नं, तद् पिण्ड विषयकम्। अत्र गृहं, गृहं गृहे गृहाः भवति वा? भवति। इमे गृहाः इत्यपि प्रयोगः साधु, किन्तु केवलं बहुवचने, केवलं बहुवचने। तर्हि निश्चिंतो नैव तिष्ठति, सीसीटीवी देखता रहेगा, घर पे कोई आ तो नहीं है। ज्ञात्वापि मम सुस्थैर्यं, कोई घर उठा के ले जा सकता है क्या? घर का सामान ले जाए, घर उठा के ले जा सकता है। चौर्यं में शंकते, घर पे चोरी ना हो जाए, घर चोरी ना हो जाए इति शंकते। ददामि श्वसने कष्टं वायुदेवो न मन्यताम्। अग्निगर्भो न सूर्याग्नि विद्वन् कथयनाम् मुने। किमस्ति? धूमः, धूमज्योतिः सलिलवर्तां सन्निपातः मित्र वाराणसीयोऽहं, मित्र वाराणसीयोऽहं विद्वन् मुखस्य रञ्जकं दुर्वास शत्रुरूपेण विश्वमित्रं भवाम्यहम्। विश्वमित्रम् अथवा विश्वामित्रम्, विश्वामित्रम् इत्यस्य सन्धिच्छेदं कुर्वन्तु।
विश्वस्य मित्रम इति विश्वामित्रम, नहीं, विश्वस्य अमित्रम इति विश्वामित्रम। किं स्यात्? मित्रे चार्षौ किमस्ति? मित्र शब्द अस्ति, ऋषिवाचक अस्ति, तर्हि आदिमं यत् पदमस्ति तस्य दीर्घम भविष्यति। तो ऐसा कौन सा शब्द है, ऐसे कौन से ऋषि महर्षि हैं जिनके नाम में मित्र शब्द आता है? एक ही है, एक ही है। कौन? उनके पूर्व पद को दीर्घ हो जाए, अंतिम में जो अक्षर है उसको दीर्घ हो जाए, मतलब क्या? विश्व का विश्वा हो जाए। तर्हि विश्वामित्रम यस्य सः विश्वामित्रम, विश्वामित्र किम हो, क्या होगा? मित्र मित्र, विश्वामित्र होगा। दुर्वास शत्रु रूपेण, क्या नाम था इनका? सुवास। ठीक है। कभी भी कोई माता पिता अपने बच्चे का नाम दुर से रखेंगे? दुर्योधन रखा था, सुयोधन। तो शासन था क्या? सुशासनम, क्या सुशासन। किंतु सुवास इति नामपि तस्य क्रोधः एतावान् आसीत् यत् दुर्वास इति नाम अभवत्। अवगतम्? संगीते श्राविते कर्णे शत्रुभावः कथं मतः तिष्ठन्तु रक्तपानेन खण्डुतिं कारयाम्यहम्। अशब्दः संगीते श्राविते कर्णे, आती ना आवाज मीठी मीठी। शत्रुभाव को दुश्मन क्यों समझते? दोस्त। तिष्ठन्तु रक्तपानेन खण्डुतिं कारयाम्यहम्। वर्णमाला प्रपत्रेषु नैव द्रक्ष्यति मां पृथक् व्यञ्जनं नास्ति मे मित्रं स्वरूपं मम नेत्रवत्। अनुस्वार अस्ति वा? योग वा? है ही नहीं वहां पे। अस्तु तालिकां त्यजतु एकवारं। हाँ, वदन्तु। विसर्गः खाना थोड़ी है। अनुस्वार इत्युक्ते एकमेव नेत्रं, नेत्रद्वयं। विसर्गः कैसा होता है? नेत्रवत् कृष्ण सर्पस्य उच्छ्वासः लघुचेतसः। विसर्ग का उच्चारण कैसा करना चाहिए? उच्छ्वासः लघुचेतसः। कह, किसका उच्छ्वास? नेत्रवत् कृष्ण सर्पस्य, कृष्ण सर्पस्य नेत्रे कीदृशे भवतः डॉट डॉट उच्छ्वासः लघुचेतसः। ठीक है। जैसा उसका फुफकार होता है हकार का, वैसा हकार का उच्चारण करने के लिए निर्देश है। अतः नेत्रवत् कृष्ण सर्पस्य उच्छ्वासः लघुचेतसः। पृथक्तया विसर्गस्य लेखनं वर्णमाला प्रपत्रेषु प्रायः न भवति। व्यंजनम नास्ति में मित्रम, किसी व्यंजनांत के बाद में विसर्ग देखा, अतः स्वरात् परमेव भवति। कीट वर्गे समायामि मिष्टान्नानि प्रियाणि मक्षिका। शिवस्य कुंडलं भाति राशि चक्रेपि वर्तते वृश्चिका। रज्ज्वा बद्धानि भाण्डानि मित्राणि मम नित्यशः विना मित्रेण माया हि किमपि न ददामि ते।
हार मान ली। ऊपः कथम रज्ज्वा बन्धानि भाण्डानि कुत्र भवन्ति? कूपतटे एव न वा? मित्राणि मम नित्यशः। यदि तत् पात्रं नास्ति, रज्ज्वा बद्धं पात्रं नास्ति, तर्हि भवान् जलं पातुं न शक्नोति। कूपः भवतु नाम तत्र, किन्तु विना मित्रेण मा आयाहि, नैव आयातु, तस्य किमपि न दास्यामि। अवगतम्? अग्रे शिव हि प्रथमो नाथो येषां तेषां हि सुश्रुतः कष्टहारी भवेत् कश्चित् कश्चित् च धनुलोलुपः। वैद्यः वैद्यनाथः इति प्रथमः कः? शिवः। वैद्यनाथः शिवः। चंद्र सदृश वर्णोऽहं नवनीत पितुः पिता वर्धयामि बलं किन्तु विशुद्धं लोक दुर्लभम्। दुग्धम् इतोपि पयः शब्दानि शब्दान् वदन्तु। पयः रूपाणि वदतु। रात्रो प्राप्यते मानव पयः। नरेश जी मना कर रहे हैं, पयः न प्राप्यते। भवतां कृते नास्ति पयः पानं, भवतां कृते नास्ति तत्, भवतां कृते दातव्यम्। कतिभ्यः दिनेभ्यः न प्राप्यते? कति शब्दस्य रूपाणि वदतु? एकवचने, द्विवचने, नित्यबहुवचनान्ते। सर इति पश्यतु। अस्तु। उक्तोऽहं पुरुषार्थेषु प्रथमोऽस्मि तवारिषु देवोऽपि दग्धभूतोऽहं शुको देवः। कामः कामदेवस्य वाहनं किम्? सर्वेषां देवानां वाहनानि सन्ति वा न वा? कामदेवस्य शुकः। कामदेवस्य कः? शुकः। उक्तोऽहं पुरुषार्थेषु, के पुरुषार्थाः? धर्मः, अर्थः, कामः, मोक्षः। अब पुनः अरीषु अपि अस्ति। के अरयः? कामः, क्रोधः, लोभः, मोहः, मदः, मात्सर्यम्। तर्हि कामः पुरुषार्थः अथवा शत्रुः? वयम् यदि कामतः पूर्वं धर्मः अर्थश्चास्ति तर्हि कामः मित्रम्, अन्यथा शत्रु। यदि अर्थपूर्वकं यद् उपार्जितं वित्तं, नाम धर्मपूर्वकं यद् उपार्जितं वित्तम् अस्ति, तद्वारा यस्य कामस्य पूर्तिर्भवति तत्तु मित्रम्। आपको अभिषेक करना है भगवान का, धर्म पूर्वक जो अर्थ अर्जित किया है उससे करेंगे तो क्या है, वो काम मनोरथ पूर्ण करने वाला होगा। किंतु यदि साक्षात अन्यायेन उपार्जितं वित्तं 10 वर्षाणि तिष्ठति, प्राप्ते तु 11 वर्षे समूलं तद् विनश्यति। अतः कामः अर्हि भवति यदि तत्र धर्मः न भवति। धर्म शब्दस्य अर्थं वदतु। व्युत्पत्तिः का? धार्यते ह्रियते वा लोको अनेनेति धर्मः। इतोपि यतो अभ्युदय निःश्रेयः सिद्धिः सधर्मः। निःश्रेयः रूपाणि वदन्तु। श्रेयः श्रेयसी। अग्रे ऋणानि योजयित्वैव स्वरूपं रचितं मम
ऋणानामरिरूपेण प्रयुक्ता अहं कथं पुनः मार्जनी तृणं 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 कृत्वा मार्जनी क्रियते पुनः सा मार्जनी तृणं तृणमेव अपसारयति। अवगतम्? सुदूरदेश यात्रायां युद्धकाले वा पुनः तृणं भुक्त्वा विना तैलं यातायातं करोम्यहम्। युद्ध काल में घटक चाहिए। अश्वः अश्वस्तिवा क्वचित् रामं भजे कपीशो न मरीचिका च मे प्रिया पलाश पुष्पवत् चंचुर बंधनम मे न रोचते। शुकः पलाश मुकुल भ्रांत्या शुकतुंडे पतत्यली सोऽपि जम्बूफल भ्रांत्या कमलिं धर्तुमिच्छति। पलाश मुकुल भ्रांत्या, पलाश का फूल देखा कैसा होता है? लाल लाल सा। पलाश मुकुल भ्रांत्या शुकतुंडे शुकस्य चंचम कह अलिहि भंवरा धर्तुमिच्छति। भंवरा तोते की चोंच को क्या समझ रहा है? पलाश का फूल है। और सोपी जम्बू फल भ्रांत्या, तोता क्या सोच रहा है? ये जामुन है, खा लो। जामुन की दशा होती है यथा भ्रमरः भवति। जामुन जम्बूफलम गजाननम भूतगणादिसेवितम कपित्थ जम्बू फलचारु भक्षणम्। गजाननम अर्थात विग्रहं वदन्तु गजानन शब्दस्य। गज इव आननं यस्य अशुद्धम्। गज आननम इव आननम यस्य इति गजानन। गज की तरह आनंद बोलेंगे तो सूंड से लेके पूंछ तक का पूरा गज आ जाएगा। और गज के आनंद की जैसा आनंद है जिसका, वो क्या हुआ? गजाननम भूत गणादि सेवितम कपित्थ जम्बू। ये गणेश जी कैसे हैं जी? वक्रतुंड महाकाय सूर्य मोटे मोटे हैं, हमारे जैसे हैं थोड़े थोड़े। खाते क्या है जी? मोदकम, मीठा बहुत पसंद है। तर्हि स्थूलस्य मिष्ठान्न प्रियस्य, मिष्ठान्न अथवा मिष्टान्न? मिष्टान्न। महाप्राण अल्पप्राण? मिष्टान्न प्रियस्य स्थूलस्य कुंडिलस्य कः रोगः भवति? शुगर, डायबिटीज। गणेशस्य तो न भवति। किमर्थम्? कपित्थ जम्बू फलचारु भक्षणम्। आयुर्वेद है अब यहाँ पर। इत्युक्ते यस्य मधुमेह रोगः भवति सः रेगुलेट कर्तुं शक्नोति यदि सः जम्बूफलं कपित्थफलं च खादति। बील के तरीके का एक फल होता है और जामुन, इन दोनों का सेवन करने से डायबिटीज कंट्रोल रहता है कि आयुर्वेद। उदाहरणार्थं बादाम खाओ बुद्धि तेज होगी। बादाम इत्युक्ते संस्कृते नयनोपम फलम। किमस्ति? नयनोपम फलम। इतोपि वातादः, वातादः वातम अत्तीति वातादः। वात पित्त कफ रोगः भवन्ति खलु। तर्हि वातरोगः यस्य भवति तस्य स्मृतिक्षीणता इति रोगः भवति। तर्हि तत् अत्ति इति वातादः। अवगतम्? काष्ठ वस्त्राधृता कन्या कृष्णा तीक्ष्णा च लेखिका मूर्धात् छेदेन नष्टा सा ग्रीवात् छेदेन गच्छति। अंकनी। स्पष्टम्? विदला पेटिका सैषा जायते च जलाशये मौक्तिकं हि भवत्यस्यां रजतस्य भ्रमावः। शुक्ति। अत्र चित्रे अस्ति खलु। विदला पेटिका सैषा। प्रातः प्रातः मया नित्यं दीयन्ते मुख्य सूचनाः जाते मम दिनातीते भविष्यति जराधरम्।
वार्तापत्रम् चिंता नास्ति कक्षा कदा ऑनलाइन दर्शनम् अभवत् आसीत् भवतां आवयोः परिचयः कदाचित् दशाधिकवर्षाणाम् अस्ति अस्मिन् जयपुर परिसरे एव एभिः स्वर्णपदकं प्राप्तवान् 2010 अथवा 11 मध्ये आसीत् 9 अस्तु किमस्ति उत्तरं वार्तापत्रम् क्वचिन् मृत्तिकया जातं धातुकाचादिभिश्च तत् चायं पेयं जलं तक्रं तत् विना नैव पास्यति चषकः तक्रं किम् आवश्यकमानव रविजा शशिकुन्दाभा तापहारी जगत्प्रिया वर्धते वनसंगेन नतापि यमुनापि न किम् रविजा रवि इत्युक्ते सूर्य आप एक शब्द रई मतनी ठीक है तो महाराष्ट्र में रवि बोलते उसको रविजा मतनी से बनती शशि कुंदाभा शशि सदृशी आभा अस्ति कुंदाभा शशि कीदृशी आभा भवति ऋषिणः सफेद खलु शशिकुंदाभा तापहारी जगत प्रिय कस्मै रोचते तक्रं पुनः वर्धते वनसंगेन वनम् इत्युक्ते वनम् वनम् इत्युक्ते जलम् वनम् इत्युक्ते वने जाता वने त्यक्ता वने तिष्ठति नित्यशः कन्या स्त्री सा वेश्या ये जानाति स पंडितः वने जाता नौका कहाँ होती है जल में ठीक है वन यानी जंगल नौका बनानी तो कहाँ पैदा होगी नौका पेड़ ठीक है वने जाता पेड़ के रूप में उत्पन्न हुई वने त्यक्ता छोड़ी कहाँ पानी वने जाता वने त्यक्ता वने तिष्ठति नित्यशः कन्या स्त्री नशा वेश्या पैसा दिए बिना नाव में बैठेगा कोई ठीक है तो वर्धते वन संगेन छाछ कभी कम नहीं पड़ती है सब्जी कम पड़ जाएगी मिठाई कम पड़ जाएगी रोटी कम पड़ जाएगी सलाद कम पड़ जाएगी पापड़ कम पड़ जाएगा छाछ कभी कम तक्रम कदापि न्यूनम न भवति किमर्थं वर्धते वन संगेन न तापि यमुनापि न अस्तु रक्तः पीतश्च श्वेतश्च शीतलो नैव चन्द्रमाः कश्चन दुर्लभो वृक्षः सर्पावासः चन्दन मध्यमाक्षरहीने तु शूरः कश्चित् भवाम्यहं प्रथमाक्षरहीने च वर्तेऽहं केवलं करः शूकरः कथम् अलङ्करोति यः श्लोकं स शुकः न मध्यमः अलंकरोति यह श्लोकम स शुकः न मध्यमः अलम करोति यह श्लोकम स शुकः न मध्यमः अलम करोति अलंक्रियते सुंदरता से बोलते हैं अलंकरोति यह श्लोकम स शुकः शुकः इत्युक्ते शुकदेव जी आचार्य शुकाचार्य न मध्यम है बीच का कोई नहीं एकदम उतना ही हाई लेवल का इतना बढ़िया आचार्य है क्योंकि श्लोक को कैसा बोलता है अलम करोति और पुनः अलम करोति यह श्लोकम स शुकः न मध्यमः शुकः न मध्यमः शुकः शुनकः अवगतम् अतः शूकरः
तद्विना नीलकंठस्य नामोल्लेखः कथं भवेत्? धनिकां स्वर्णहारेण प्रायः शोभास्य जायते। कंठः रत्नानां चैव पुष्पाणां काष्ठानां गोलकैः क्वचित् अर्प्यते पूज्यते चैव पूज्यानाम् अभिनन्द्यते। पूज्यानाम् अभिनन्दने। माला हारः अस्ति वा क्वचित्? वर्षर्तौ ग्रीष्मकाले च मित्ररूपे भवाम्यहं बहिर्गमनवेलायां न मां कदापि विस्मर। तो महाभारते युद्धे युद्धारंभस्य नायकः गोलाकृतिः पवित्रः सः कम्बुश्चापर नामकः। पंचतंत्र कथा आगच्छति। कम्बुग्रीवः नाम कच्छपः। मूर्खेण तुल्यन्ति माम, है ना? एकमेव तो मम कष्टम मूर्खेण तुल्यन्ति माम। शंख क्या कहता है? मेरा एक ही कष्ट है, मूर्ख से तुलना कर दे। टपोल शंख है ये। शंख से तुलना क्यों? शंख में कुछ ठहरता नहीं और इधर भी कुछ है। लंबकर्णो गणेशो न शीघ्रधावी न घोटकः रक्तमित्रो हि दुर्वासा कोमलदेहिनं वद। उत्तरं तत्रैव अस्ति, निगूहितम् उक्तम्। शशकः लंबकर्णो, शशकस्य कर्णौ कीदृशौ भवतः? लंबौ। गणेशः नास्ति। शीघ्रधावी न घोटकः। रक्तनेत्रो न दुर्वासा। कस्य नेत्रे? रक्तवर्णीय। कोमलदेहिनं वद, तस्य देहः क्षिप्रज्वलनशीलं तत् तैलं काष्ठं न चिन्त्यताम्। मम पितुः कन्या तस्या भ्रातुश्च कन्यका तस्याश्च रक्तसंबन्धे ओहमिति विचिन्त्यताम्। भ्राता छन्दशास्त्रस्य मुख्योऽस्मि ममैवेषो विनायकः मम तंत्रप्रतिष्ठायां नागराः सन्ति भारते। गणः द्वयोरक्षरयोः शब्दः फलसारस्य वाचकः विपरीत क्रमे जाते जलाशयार्थकं पदम्। रसः सरः रूपाणि वदन्तु। सरः सरसी क्या कहा? साक्षरा विपरीताश्चेत् राक्षसा एव केवलम्। सरसा विपरीतश्चेत् सरसत्वं न मुच्यते। साक्षराः विपरीताः क्या हो जाएगा? साक्षर का राक्षस हो जाएगा। साक्षराः विपरीताश्चेत् राक्षसा एव केवलम्। सरसा विपरीताश्चेत् सरसत्वं न मुच्यते। अतः सरः रसः। आर्योस्मि मध्यमे लोपे शिष्याणां हितचिन्तकः आचार्य। महाविचित्र दंडोयम रसेन परिपूरितः इक्षुदण्डः। रक्तवर्णा क्वचिच्चाहं क्वचिच्च हरिणा शृणु हरिता शृणु भोजने चाप्यभीष्टाहं भुक्ता चेत् जलाकांक्षिणी। मरीचिका लाल मिर्च हरी मिर्च, मिर्च बड़ी तेज है। क्षणे भूमौ क्षणे वृक्षे चंचला फूलपुच्छिका शरीरे सन्ति रेखाश्च मूषिकाकृतिरस्तिका। गिलहरी संस्कृत है ना? गिलहरी के संस्कृत पदमपि भवितुमर्हति। गिलितुं हरति इति गिलहरी। एतद् व्याकरणस्य वैशिष्ट्यम्। चिक्रोडा काष्ठेन निर्मिते देहे अष्टौ भवन्ति मुखानि वै
जिह्वाया सर्वथा भावे का भूते मधुरस्वरम। वंशिका वेणु। आत्म प्रसारिते जाले नरो बद्धा भवन्ति वै रक्षन्ति स्वात्मनो रक्तं पुनः सुखेन शीरते। मशकधानी नव गृहिणीं द्वारपालस्य हृत्वा स्वामी बहिर्गतः तथापि स्वामी भक्तोऽयं द्वारे धैर्येण तिष्ठति। ताल तस्य गृहिणी का कुंचिका कस्य पार्श्वे गृहस्वामिनः पार्श्वे तथापि एषः सुस्थिरः भवति। तालः नैव रज्जु सुदीर्घेयं कृष्णकाया न सर्पिणी सौंदर्यवर्धनी बद्धाः श्रृंगारेषु च गण्यते। वेणी 16 श्रृंगार में आती। जातस्य कीदृशो मृत्यु विष्णु भक्तोऽस्ति को महान् सुस्थिरार्थे च कः शब्दो दीयतामेकमुत्तरम्। जातस्य हि ध्रुवो मृत्युः विष्णु भक्तोऽस्ति को महान् ध्रुवः सुस्थिरार्थे च कः दीयतामेकमुत्तरम् ध्रुवः। पुष्पहारो प्रहारो वा शिरसे दाप्यते मया अदन्तस्यैकदन्तस्य पूर्णदन्तस्य चास्म्यहम्। गुरु शब्दः किमन्तकः अदन्तः। मम गुरो मुखे दन्ताः न सन्ति अतः स अदन्तः। किमुत्तरम्? हार मान ली। जिह्वा। आपको माला पहनाएंगे कि जूता मारेंगे जिह्वा पे डिपेंड करता है। शिर से दाप्यते मया वो जैसा बोलेगी वैसा होगा आपके साथ है। अदंतस्य जिसके दांत नहीं है, एक दंतस्य जिसका एक दांत है, पूर्ण दंतस्य आप लोग हैं सभी का है जिह्वा। सर्वस्वं वणिजां ख्याता भिन्नार्थो नाटके मम राक्षस नाटके पूर्व सर्वाभीष्ट प्रदायिका। मुद्रा मुद्रा राक्षसमिति नाटकमस्ति। देहो लब्धो महाभूतैः पाकगृहे वसाम्यहम् अदर्शनेन मे लोपः शैत्ये नूनं भविष्यति। पंचभिः महाभूतैः निर्मितः शैत्ये न दृश्यते प्रायः। घटः कथं घट निर्माणाय किं किम् आवश्यकम्? मृत्तिका जलम् अग्निः वायुः अस्त्येव। घटाकाशः पटाकाशः घटाकाशः। दन्तैः शतेन शोभेहम् मस्तकाङ्कुर साधकः मद्विना स्नातबालापि नैव स्नातेति भासते। कंकतम नाई नहीं क्या पूछते ना, बाल नहीं बनाया तो नहा के, अरे अभी अभी नहा के आई हूँ, अरे बाल नहीं बनाए इसलिए लग रही नाई नहीं आ रही। अस्तु मस्तकांकुर साधकः। मस्तक के अंकुर क्या है? माथे पे कौन से अंकुर निकलते हैं? केशः। वानरेण फलम पीतम आश्चर्यमत्र कीदृशम् भुक्तम यत्तेन भोक्तव्यम् फलस्य वद नाम किम्? वानरेण फलम पीतम। अत्र आश्चर्यं किमस्ति? पीतम चेत् पीतम कदली। अत्र अन्वयः कर्तव्यः। वानरेण पीतं फलं भुक्तं यत्तेन भोक्तव्यं तद् भुक्तम्। आश्चर्यमत्र कीदृशं? तत् पीतं फलं किमस्ति? कदली।
अतः किमस्ति उत्तरम्? भीता अपि प्रतीक्षन्ते नेच्छन्तोऽपि स्मरन्ति माम् आगमे स्वागतं नास्ति निर्गमे हर्षदायिका। परीक्षा न वा? सदैव स्मरन्ति नेच्छन्ति तथापि स्मरन्ति आगमे स्वागतं नास्ति निर्गमे परीक्षा। वेदव्यासेन नैवोक्ता द्रोणस्त्रीं मामजानता अपां शरणभूतास्मि भवद्गेहे भवाम्यहम्। द्रोणी वेदव्यासेन नोक्तं महाभारते द्रोणी विषये किमपि नोक्तं। द्रोणस्त्रीं द्रोणः भवति चेत् द्रोणी भवति तां द्रोणीं वेदव्यास महोदयः न जानाति स्म। अतः अपां शरणभूतास्मि। अब शब्दस्य रूपाणि वदन्तु। एकवचने द्विवचने पंजाब उर्दू में कहते हैं आबे जमजम। नाम सुना? ये जो मक्का मदीना जाते हैं आबे जमजम पीते हैं। आब माने पानी। पंजाब 5 आब हैं, दरियाएं हैं। पंचनद प्रदेश की उच्यते खलु। अतः उर्दू भाषायां आब इति शब्दः संस्कृतस्य आप इति शब्दः शब्दात् निष्पन्नः। शनैश्चरोऽपि पिण्डो न वसामि कवचे सदा विष्णुश्च मम रूपेण संजातो गिरिधारकः। गिरिधारकः कथम् अभवत्? समुद्रमन्थन काले अस्ति। जन्मना कृष्णदेवस्य पवित्रावे धरामता आयान्ति साधवो नात्र नेतो गच्छन्ति दुर्जनाः। कारागृहम् न वा? जन्मना कृष्णदेवस्य पवित्रावे धरामता कारावास। कभी जेल गए हो? मैं गया हूं, सच्ची। हमारे इसी सर भी गए थे। योग दिवसस्य आचरणं कारागृहे कृतं तर्हि ये केऽपि तत्र अपराधिनः आसन् तैः सह अस्माभिः योगचर्या कृता। अतः तद स्थानं पवित्रम, क्योंकि वहां सारे पाप गल जाते हैं। जो दोषी जाता है उसके सारे अपराध कालक्रम से क्षीण हो जाते हैं। तभी तो निर्दोष लोग केवल समाज में आता है। बा इज्जत आयांति साधवो नात्र। हमारा क्या काम है? आप लोग तो साधु, हम तो दुष्ट है इसलिए चले गए। नेतो गच्छन्ति दुर्जनाः। अस्तु। यदस्ति धपयोर्मध्ये पूर्ववर्णेन मिश्रितं लोकयात्रा विधानार्थं किमर्ज्यं स परिश्रमम्। धपयोर्मध्ये किम् अस्ति? त थ द ध न ध न प फ। ध और प के बीच में क्या है? उसके पहले वाले के सहित बोलो। धन। धनम। अब भारहीना तृणं नास्ति द्विमुखी नैव सर्पिणी स्पर्शं विनैव पात्रस्य पेयं पातुं सहायिका। स्ट्रॉ, नलिका। अस्ति पंजरहीनोऽहं शिरो मे नैव वर्तते निरंगुली भुजे स्तो मे विद्वन् कथय नाम मे। संस्कृत पदम किम? युतकम अस्ति वा? युतकम अस्ति खलु उपान्ति में। वने मम समुत्पत्तिर्वने च मम यौवनम् अभावे सेतु बन्धस्य धनं दत्त्वा प्रयुज्यताम्। पश्यतु तालिकायां नौका। वने मम समुत्पत्तिः कुत्र? कानने। पुनः वने च मम यौवनं कुत्र तिष्ठति? जले।
वाद्यमेकं विचित्रं किं यथा पादस्तथा शिरः उदरे तनुता तस्य रज्ज्वा बद्धं हि सर्वतः। उदरे तनुता तस्य डमरुः कथं भवति ईदृशम् उदरे तनुता तस्य रज्ज्वा बद्धं हि सर्वतः यथा पादः तथा शिरः। मध्यवर्णयोर्लोपे रता कापि भवाम्यहम् आद्यक्षर विहीना तु केवलं सिकता पदम्। रसिकता मध्यवर्णयोर्लोपे रता र सिक को निकाल दो रता रता और आदि वर्ण विहीना सिकता रसिकता। व्यतिक्रमेण तालस्य यदपि स्त्रीपदं भवेत् तन्मध्ये जिप् पदं दत्वा कीदृशी नूतना वधूः लज्जिता। तालः इति शब्दः विपर्यासेण लता तन्मध्ये जिप् पदे दत्ते लज्जिता। प्रातः प्रातः समुत्थाय बाले कूपात् जलं घटे यो जानाति क्रियां वाक्ये स विद्वान् नात्र संशयः। प्रातः कथम प्रापूर्णे धातु प्राति प्रातः प्रांति विसर्गस्योपसर्गात् वै वैकल्पिकाव्यये परे अव्यये निश्चितार्थके गृहस्थो जायते नरः। विवाहः विशेषस्योपसर्गात् वै वैकल्पिकाव्यये परे वा इति शब्दस्य किं वैशिष्ट्यम् शाकाय वा लवणाय वा अथवा इत्यर्थकः। यदि वाक्यांते भवति चेत् गच्छति वा तदानीम् अतः अपि इति शब्दस्य प्रयोगे पुनः वा इति शब्दस्य प्रयोगे वाक्ये स्थानं महत्वपूर्णं भवति अन्यथा अर्थः विद्यते। अहमपि गच्छामि अपि अहं गच्छामि अर्थः भिन्नः। अपि अहं गच्छामि इत्युक्ते प्रश्नवाचकः प्रश्नवाचकं वाक्यम् अपि अहं गच्छामि अपि जानाति वा अपि जानाति अवगतम्। अतः अपि यदि वाक्यारम्भे भवति चेत् वाक्यं प्रश्नाकुलं करोति वा इति वाक्यान्ते भवति चेत् वाक्यं प्रश्नाकुलं करोति। शतम् 92 अर्थात 11 अर्थात एकादश संख्या कहते हैं। इदानीं निष्ठानं क्रियापदमस्ति नहीं इदानीं जातं प्रायः आयुषो वाचके शब्दे अक्षरे द्वे समाहिते विपरीत क्रमे जाते खाद्यान्न वाचको भवेत्। आयुषः वाचकः शब्दः अस्ति वयः तस्य विपरीत क्रमे यवः यवः इति खाद्यान्नम्। विवाह योग्य कन्याया जनको यं प्रतीक्षते तस्य व्यतिक्रमे जाते ध्वनिश्च वाचको भवेत्। रवः वरः रवः ध्वनिः वरः प्रतीक्षते। इदानीं व्याकरणे क्रियारूपो बलरूपेणैव वैद्यके रसायनेषु तत्त्वं हि एकमेव पदं तथा। धातुः अर्थवत् प्रत्ययः किमस्ति धातु रधातुः इत्युक्तं खलु अधातुः अतः अधातु इत्युक्ते रोगी धातुः इत्युक्ते बलवान्। ग्रीष्मे तापे जनिं प्राप्य संकुचति करोस्थले स्पर्श मात्रेण वायोश्च शीघ्रमेव विनश्यति। अवगतम्? स्वेदः
अंधकार निरोधाय स्वात्माहुतिं करोम्यहं प्रज्वलति शरीरं मे अश्रूणि तेन पतन्ति वै। सिक्तवर्तिका सिक्तवर्तिका प्रथमाक्षर नाशे हि शेषं पदं पुरं स्मृतं कंकणाभूषणं नास्ति नूपुरम्। त्रिदेवा धनुजान् हन्ति यन्ति दैत्या इतस्ततः क्रियापदस्य दोषश्चेत् शीघ्रं सूचयतु प्रधीः। हन्ति इति धनन्ति इति स्यात्। किमर्थम्? रूपाणि वदन्तु। अतः त्रिदेवाः धनुजान् घ्नन्ति इति रूपं भवेत्। राक्षसेभ्यो वरं प्राप्तुं नुनाव परमं शिवं वाक्ये कर्तृपदं गुप्तं शब्दविधेयो वक्षति। कर्तृपदम, ये जो वाक्य है, राक्षसेभ्यः वरं प्राप्तुं नुनाव परमं शिवम, कर्तृपदम प्रथमांतकम राक्षसेभ्यः कथम्? इभ्यः इत्युक्ते राजा, राक्षसजनेभ्यः राक्षसराजः। कः? रावणः। राक्षसेभ्यः वरं प्राप्तुं, रावणः वरं प्राप्तुं नुनाव, नुनाव इत्युक्ते कस्य नकारस्य? ललाट तिलकोपेतं कृष्णं कमललोचनम्। अत्र क्रियापदं गुप्तं यो जानाति स पंडितः। ललाट तिलकोपेतः कृष्णः कमललोचनः, अत्र क्रियापदं गुप्तं यो जानाति स पंडितः। तिलकोपेतः इत्युक्ते तिलकं धृतवान् इति, तिलकयुक्तः। ललाट कथं? खेलने अर्थे इति धातुरस्ति ललाट, अवगतम्? अतः भवन्तः सर्वेपि विजयिनः एकवारं कर्तध्वनिं कुर्वन्तु आत्मनः कृते। 100% सर्वेषु विजेतारः। इदानीं मिष्टान्नेन समापयेत्। मया तावत्कालं न नीयते। मया बारं उच्यते यत् कक्षायां भवन्तः प्रसन्नाः भवन्तु, तथापि भवन्तः प्रसन्नाः न भवन्ति। किन्तु एतेषां व्याख्यानं श्रावं भवतां सर्वेषां मुखं प्रसन्नं दृष्टम्। अतः तावत् लक्षणे व्याकरणम् इति चलति। वयं सूत्राणि आधारीकृत्य पाठयामः। एते साक्षात् लक्ष्यमेव पाठितवन्तः। तथा च भवतां सर्वेषां मुखं प्रसन्नम् इदानीं दृश्यते। तथा च एतेषाम् आगमनेन इदानीं मिष्टान्नस्यापि व्यवस्था जाता अस्ति। अतः भवन्तः सर्वे मिष्टान्नं स्वीकुर्वन्तु। एतेभ्यः परम संयोजकेभ्यः आचार्य कुलदीप सर्वमहोदयेभ्यः अनुजेभ्यः कार्तज्ञं निवेद्य इदानीं गुरुवासरे सम्प्राप्ताः सन्ति। अतः शीघ्रं